ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகாபெரிவா சரணம். நமஸ்காரம். நாராயணியமில் இப்போ 81வது தசகத்திலேருந்து படிக்கலான் இருக்கேன். ஓம் ஸ்ரீ ஹரையே நமஹ. ஸ்னிக்தாம் முக்தாம் சததமபிதாம் லாலயல் சத்யபாமாம் யாதோ பூயः சக खलु तया यान्यसेनी विवाहौ पार्थप्रीत्यै पुनरपि मना गास्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविधाय गतो भूः। भद्रां भद्रां भवदवरजां कौरवेनार्थ्यमानां त्वद्वाचा तामहृतकुहनामस्करी शक्रशूणुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां काळिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञा मध्ये सपदि जहृषे मित्रविन्दामवन्ती। सत्यां गत्वा पुनरुदवहो नग्नजिल्नन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरथ ते देवसन्तर्तनात्याः तत्सोदर्यां वरद भवतः सापि वैतृष्वसेयी। पाताद्यैरप्यकृतलवणं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा सपरमवृता लक्ष्मणामद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोतत्वं सुरपतिगिरा भौमदुश्चेष्टितानि भौमदुश्चेष्टितानि। स्मृता यातं पक्षिप्रवरम् अधिरूढस्त्वमगमो वहर्णङ्के भामा मुपवनमिवारातिभवनौ विभिन्दन् दुर्गाणि त्रुटितपृथुना शोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुथा शोणितपुरं मुरस्वां पञ्चास्यो जलधिवनमध्यादुतपतत् सचक्रे चक्रेण प्रदलितशिरामंशु भवतां चतुर्दन्तैर्दन्ता वलपतिभिरिन्धानसमरौ रथाङ्केन छित्त्वा नरकमकरोस्तीर्णनरकौ। स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिगैतनागाणिजपुरी गलेनाबद्धानां स्वकतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिं च विपुलाम्। भौमापाहृतकुण्डलं तददिते दातुं प्रयातो दिवं शक्राद्यैर्महितः समौ दयितयाद्युस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुरुषाभिपतितो जित्वेन्द्रमभ्यागमस्तत्तु श्रीमददोषयितृष इति व्याख्यातुमेवा कृताः. कल्पद्रुं सत्यभामा भवनभुवि सृजन् द्व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुलालयन् केलिभेदैः आचर्या नारदलोकित विविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेश. ஓம் ஸ்ரீ ஹரயே நமஹ. தசகம் 82. பிரத்யும்னோ ரௌக்மிணேயः சகலு தவ கலா शम्बरेणाहृतस्तौ हत्वा रत्या सहाप्तो निजपुरमहररुक्मिकन्या च धन्यां तत्पुत्रोतानिरुद्धो गुणनिधिरवहत् रोचना रुक्मिपौत्रीं तत्रोत्वा हे गतस्वम्यवधि मुसलिना रुक्म्यपि द्यूतवैरात्. बाणस्य सबलिसुतस्य सहस्रबाहो माहेश्वरस्य महिता दुहिता किलोषां त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहातुराभूत्. योगिन्यतीव कुशला खलु चित्रलेखा तस्या सखी विलिखति तरुणानशेषान् तत्रानिरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात्. कन्यापुरे दयितया सुखमारमन्तं चैनं कथञ्चन भवन् ऋषि शर्वबन्धौ श्रीनारदोक्ततदुतन्दतुरन्दरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्धाः. पुरीपालशैलप्रियदुहितृनाथोऽस्य भगवान् समौ भूतवरातैः यदुबलमशङ्कौ निरुरुधे. महाप्राणोपाणो चडिति युयुधानेन युयुधे गुहप्रद्युम्नेन त्वमपि पुरहन्त्रा जगटिषे. निरुद्धाशेषास्त्रे मुमुहुषितवास्त्रेण गिरिशे धृता भूता भीताः प्रमथकुलवीराः प्रमथिताः. परास्कन्दस्कन्दः कुसुमशरबाणैः च सचिवः सकुम्भाण्डो भाण्डौ नवमिव बलेनाशुबिभिदे. चापानां पञ्चशत्या प्रसभमुपगते छिन्नचापेतबाणे व्यथे याते समेतो ज्वरपतिरशनैः अज्वरी त्वज्वरेण. ज्ञानी स्तुत्वा तत्त्वा तव चरितजुषां विज्वरं सज्वरोगात्. प्रायोऽन्तर्ज्ञानवन्तोऽपि च बहुतमसा रौद्रचेष्टा हि रौद्राः. बाणं नानायुधोग्रं पुनरपि पतितं दर्भदोषात् वितन्वन् निर्लूनाशेषतोषं सपदि बुबुदुषा शङ्करेणोपगीतः। तद्वाचाशिष्टबाहु द्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा दत्तमानो निजपुरमघमघ सानिरुद्धः सघोषः। मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणे यमौ बालानीतौ दवदहनपाणे निलसखौ विधिं वत्सस्ते ये गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते। द्विजरुषाकृकलासवपुर्धरं नृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिमनुत्तमा मुपदिशन् पवनेश्वर पाहि माम्। ஓம் ஸ்ரீ ஹரயே நமஹ. தசகம் 83. ராமேத்த கோகுலகதே பிரமதா பிரசக்தே हूतानुपेत यमुनादमने मदान्धे स्वैरं समारमति सेवकवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रक वासुदेवः। नारायणोऽहमवतीर्ण इहास्मि भूमौ दत्से किल त्वमपि मा महलक्षणानि उत्सृज्य तानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायां। दूते तयातवति यादवसैनिकैः स्वं यातो ददर्शितवपुः किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्कमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलं। कालायसौ निजसुदर्शनमस्य तोस्य कालानलोत्करकिरेण सुदर्शनेन शीशं चकर्तितममर्दित चास्य सेनां तन्मित्रकाशिपशिरोऽपि चकर्त काश्यां। जालेन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमदिचिरं सह सायुज्यमेव भवदैक्यधियागतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात् कथमित्यवेयात्। काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः शर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाणरणातिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत् सममभ्यमुञ्चत्। तालप्रमाणचरणामखिलं दहन्ति कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमाशु विससर्जितकालचक्रम्। अभ्योपतत्यमितधाम्नि भवन्महास्त्रे हाहेति विधृतवती खलु घोरकृत्या रोषात् सुदक्षिणमदक्षिणचेष्टितं तं पुप्लोषचक्रमपि काशीपुरीमदाक्षीत्। स खलु विविधो रक्षो घाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा कलतां गतः। नरकस शिवो देशक्लेशं सृजन्नगरान्तिके झटिति हलिना युध्यन्नद्धापपात तलाहतः। साम्बं कौरव्यपुत्रिहरणनियमितं सान्त्वनाति कुरूणां यातस्तद्वाक्यरोषादृतकरिनगरो मोचयामास रामः। ते गाथ्या पाण्डवेयैः इति यतु पृतनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे। ஓம் ஸ்ரீ ஹரயே நமஹ. தசகம் 84. क्वचिदत तपनोपरागकाले पुरि निदधत्कृतवर्मकामसूनु यदुकुलमहिलावृतः सुतीर्थौ समुपगतोऽसि समन्तपञ्चकाख्यौ बहुतरजनताहिताय तत्र त्वमपि पुनर्विनिमज्जतीर्थतोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलथा कुरु पाण्डवादिमित्रैः। तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदितभवदाहृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः। तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकादुपकम्यमानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूसरसं त्वमन्वयासीः। सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदान्नितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचेन्यलैषीः। रिपुजनकलहैः पुनः पुनर्मे समुपगतैरियती विलम्बनाभूत् इति कृतपरिरम्भणे त्वयि द्राक् अतिविवशा खलु राधिका निलील्ये। अपगतविरहव्यथास्तदा ताः रहसि विधाय ददात तत्त्वबोधं परमसुखचितात्मकोऽहमात्मेति उदयतु वस्फुटमेव चेतसीति। सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवतमुतः परन्तु तासां परमसुखैक्यमयी भवद्विचिन्ता। मुनिवरनिवहैस्तवात्तपित्रा दुरितशमाय शुभानि पृच्छ्यमाणैः त्वयि सति किमिदं शुभान्तरैरिति उरुहसितैरपि याजितस्तदासौ। सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहितास्त्रिमासमात्रं भवदनुषङ्गरसं पुरेव भेजुः। व्यपगमसमये समेत्य राधा दृढमुपगूह्य निरीक्ष्य वीतखेदां प्रमुदितहृदयपुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः। ஓம் ஸ்ரீ ஹரயே நமஹ. தசகம் 85. ततो मगधभूप्लुता चिरनिरोधसंक्लेशितौ शताष्टकयुतायुतद्वितीयमीश भूमिभृताम् अनाथशरणाय ते कमपि पुरुषं प्राहिणोत् अयाचत समागत क्षपणमेव किं भूयसा। इयासुरभिमागधं तदनु नारदोदीरितात् युधिष्ठिरमगोद्यमादुभयकार्यपर्याकुलः विरुद्धजैनोद्वरादुभयसिद्धिरित्युद्धवे शशंशुषि समं पुरमिहेतयौधिष्ठिरीम्। अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्नः भक्तदासायितं भवन्तमयि मागधे प्रहितवान् स भीमार्जुनम्। गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो ययाच समरोत्सवं द्विजमिषेण तं मागधम्। अपूर्णसुकृतं त्वमं पवनजेन सङ्ग्रामयन् निरीक्ष्य सह जिष्णुना त्वमपि राजयुध्वा स्थितः। अशान्तसमरोदतं विटपपाटना संजया निपात्य जरससुतं पवनजेन निष्पाटितं विमुच्य नृपतीन् मुदा समनुगृह्य भक्तिं परां दिदेशितगदस्पृहानपि च धर्मगुप्त्यै भुवः प्रचकृषि युधिष्ठिरे तदनुराजसूयाद्वरं प्रसन्नभृतगीभव सकलराजकव्याकुलं त्वमप्ययि जगत्पते द्विजपदावने जादिकं चकत्त किमु कथ्यते नुभवरस्य भाग्योन्नतिः। ततः सवनकर्मणि प्रवरमख्य पूजाविधिं विचार्य सह देववागनुकथः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ। ततः सबदि चेदिवो मुनिनृपेषु तिष्ठत्स्वहो सभा जयति को जटः पशुपदुर्दुरूढं वटुम् इति त्वयि स दुर्वचो विततिमुद्वमन्नासनात् उदापदुदायुधः समपतन्नमु पाण्डवाः। निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरो धनुजधारिणा स्वारिणा जनुस्तृतयलब्धया सततचिन्तया शुद्धधीः त्वया स परमेकताममृतयोगिनां दुर्लभाम्। ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलसतु सुयोधनो दुतमना सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत्। तदा हसितमुत्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुजृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलय पाहि मामामयात्। ॐ ஸ்ரீ ஹரையே நமஹ. இப்போ 81லேருந்து 85 வரைக்கும் படிச்சிருக்கேன். ஓம் ஸ்ரீ குருவாயூரப்பா சரணம். ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகாபெரிவா சரணம். நமஸ்காரம்.